पेज नंबर 195 सा संस्कृतं न जानाति वयं संस्कृतं जानीमः आरक्षकः चोरं गृह्णाति महिला शाटिकां क्रीणाति ते शिष्टाचारं न जानन्ति गृहिणी रोटिकां ददाति अनुजः चित्रं दर्शयति वैद्याः औषधं ददति भवन्तः पुस्तकानि क्रीणन्ति वयं दुर्जनं न जानीमः आवां फलानि क्रीणीवः ते कोलाहलं शृण्वन्ति वयं गीतं शृणुमः तौ रामायणं शृणुतः साधकः ध्यानं करोति पुरुषाः भोजनं कुर्वन्ति वयं सत्कार्यं कुर्मः ताः समाजसेवां कुर्वन्ति सः शक्नोति वयं शक्नुमः बालाः कन्दुकं गृह्णन्ति वयं पुष्पाणि दद्मः। ओम तत्सत्।